मत्स्याकृतिधर जय देवेश वेदविबोधक कूर्मस्वरूप मन्दरगिरिधरसूकररूप भूमिविधारक जय देवेश काञ्चन लोचन नरहरिरूप दुष्टहिरण्यकपञ्चन जय भो जय जय वामनबलिविध्वंसिन् दुष्टकुलान्तकभार्गवरूपा जय विश्रवसहसुतविध्वंसिन् जय कंसारे यदुकुलतिलका जय वृन्दावनचर देवेश देवकीनन्दननन्दकुमार जय गोवर्धनधर वत्सारे धेनुकभञ्जन जय कंसारे रुक्मिणिनायक जय गोविन्द सत्यावल्लभपाण्डवबन्धो खगवरवाहन पीठारे जय मुरभञ्जन पार्थसकेतुम् भौमविनाशक दुर्जन हारिन् सज्जन पालक जय देवेश शुभगुणगणपूरित विश्वेश जयपुरुषोत्तमनित्यविबोधा भूमिभरान्तककारणरूपा का जयखर भञ्जनदेववरेण्य विधिभवमुखसुरसततसुवन्दित सच्चरणाम्बुजकञ्जसुनेत्रा सकलसुरासुरनिग्रहकारिन् पूतनि मारण जय देवेश यद्भ्रूविभ्रममत्राता सृष्टिस्थितिनयं सर्वं स्थिरचरवल्लभसत्वं जय भो जय य मलार्जुनभञ्जनमूर्ति जयगोपी पाञ्चाली परिपालन जय भो जयगोपीजनरञ्जन जय भो जय रासोत्सवरतलक्ष्मीश सततसुखार्णम जय कञ्जाक्ष जय जननीकरपाशसुबद्धहरणनवनीतस्य सुरेश बालक्रीडनपर जय भो मुनिवरवन्दितपादपद्मेश कालियफणिपणमर्दन जय भो द्विजपत्न्यर्पितमत्सि विभोनम् क्षीराम्बुधि कृतनिलयन देव वरद महाबल जय जय कान्ता दुर्जन मोहक का स्वरूप सज्जन बोधक कल्किस्वरूपा जययुगकृदुर्जन विध्वंसिन् जय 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 भो जय विश्वात्मन् इति मन्त्रं पठन्नेव कुर्यान्नी राजनं बुधः घटिकाद्वयशिष्टायां स्नानं कुर्याद्याथाविधि